अथ 13 सर्गः। पुनः प्राप्ते वसन्ते तु पूर्णः संवत्सरोऽभवत्। प्रसवार्थम् गतो यष्टुम् हयमेधेन वीर्यवान्। अभिवाद्य वसिष्ठम् च न्यायतः प्रतिपूज्य च अब्रवीत् प्रश्रितम् वाक्यम् प्रसवार्थम् द्विजोत्तमम्। यज्ञो मे क्रियताम् ब्रह्मन् यथोक्तम् मुनिपुङ्गवा। यथा न विघ्नाः क्रियन्ते यज्ञाङ्गेषु विधीयताम्। भवान् स्निग्धः सुहन्मह्यम् गुरुश्च परमो महान्। वोढव्यो भवता चैव भारो यज्ञस्य चोद्यतः। तथेति च स राजानमब्रवीद्विजसत्तमः। करिष्ये सर्वमेवैतद्भवता यत्समर्थितम्। ततोऽब्रवीद्विजान् वृद्धान् यज्ञकर्मसु निष्ठितान्। स्थापत्ये निष्ठितांश्चैव वृद्धान् परमधार्मिकान्। कर्मान्तिकान् शिल्पकारान् वर्धकीन् खनकानपि। गणकान् शिल्पिनश्चैव तथैव नटनर्तकान्। तथा शुचीन् शास्त्रविदः पुरुषान् सुबहुश्रुतान्। यज्ञकर्म समीहन्ताम् भवन्तो राजशासनात्। इष्टका बहुसाहस्री शीघ्रमानीयतामिति। उपकार्याः क्रियन्ताम् च राज्ञो बहुगुणान्विताः। ब्राह्मणावसथाश्चैव कर्तव्याः शतशः शुभाः। भक्ष्यान्नपानैर्बहुभिः समुपेताः सुनिष्ठिताः। तथा पौरजनस्यापि कर्तव्याश्च सुविस्तराः। आगतानाम् सुदूराच्च पार्थिवानाम् पृथक् पृथक्। वाजिवारणशालाश्च तथा शय्यागृहाणि च। भटानाम् महदावासा वैदेशिकनिवासिनाम्। आवासा बहुभक्ष्या वै सर्वकामैरुपस्थिताः। तथा पौरजनस्यापि जनस्य बहुशोभनम्। दातव्यमन्नम् विधिवत् सत्कृत्य न तु लीलया। सर्वे वर्णा यथा पूजाम् प्राप्नुवन्ति सुसत्कृताः। न चावज्ञा प्रयोक्तव्या कामक्रोधवशादपि। यज्ञकर्मसु ये व्यग्राः पुरुषाः शिल्पिनस्तथा। तेषामपि विशेषेण पूजा कार्या यथाक्रमम्। ये स्युः सम्पूजिताः सर्वे वसुभिर्भोजनेन च। यथा सर्वम् सुविहितम् न किञ्चित् परिहीयते। तथा भवन्तः कुर्वन्तु प्रीतियुक्तेन चेतसा। ततः सर्वे समागम्य वसिष्ठमिदमब्रुवन्। यथेष्टम् तत्सुविहितम् न किञ्चित् परिहीयते। यथोक्तम् तत्करिष्यामो न किञ्चित् परिहास्यते। ततः सुमन्त्रमाहूय वसिष्ठो वाक्यमब्रवीत्। निमन्त्रयस्व नृपतीन् पृथिव्याम् ये च धार्मिकाः। ब्राह्मणान् क्षत्रियान् वैश्यान् शूद्रांश्चैव सहस्रशः। समानयस्व सत्कृत्य सर्वदेशेषु मानवान्। मिथिलाधिपतिम् शूरम् जनकम् सत्यवादिनम्। तमानय महाभागम् स्वयमेव सुसत्कृतम्। पूर्वम् सम्बन्धिनम् ज्ञात्वा ततः पूर्वम् ब्रवीमि ते। तथा काशीपतिम् स्निग्धम् सततम् प्रियवादिनम्। सद्वृत्तम् देवसङ्काशम् स्वयमेवानयस्वः। तथा केकयराजानम् वृद्धम् परमधार्मिकम्। श्वशुरम् राजसिंहस्य सपुत्रम् तमिहानय। अङ्गेश्वरम् महेश्वासम् रोमपादम् सुसत्कृतम्। वयस्यम् राजसिंहस्य सपुत्रम् तमिहानय। तथा कोसलराजानम् भानुमन्तम् सुसत्कृतम्। मगधाधिपतिम् शूरम् सर्वशास्त्रविशारदम्। प्राप्तिज्ञम् परमोदारम् सत्कृतम् पुरुषर्षभम्। राज्ञः शासनमादाय चोदयस्व नृपर्षभान्। प्राचीनान् सिन्धुसौवीरान् सौराष्ट्रेयांश्च पार्थिवान्। दाक्षिणात्यान् नरेन्द्रांश्च समस्तानानयस्वः। सन्ति स्निग्धाश्च ये चान्ये राजानः पृथिवीतले। तानानय यथा क्षिप्तम् सानुगान् सह बान्धवान्। एताम् दूतैर्महाभागैरानयस्व नृपाज्ञया। वसिष्ठवाक्यम् तच्छ्रुत्वा सुमन्त्रस्त्वरितम् तदा। व्यादिशत्पुरुषांस्तत्र राज्ञामानयने शुभान्। स्वयमेव हि धर्मात्मा प्रयातो मुनिशासनात्।
स्वमन्त्रस्त्वरितो भूत्वा समानेतुम् महामतिः ते च कर्मान्तिकाः सर्वे वसिष्ठाय महर्षये सर्वम् निवेदयन्ति स्म यज्ञे यदुपकल्पितम् ततः प्रीतो द्विजश्रेष्ठस्तान् सर्वान् मुनिरब्रवीत् अवज्ञया न दातव्यम् कस्यचिल्लीलयापि वा अवज्ञया कृतम् हन्याद्दातारम् नात्र संशयः ततः कैश्चिदहोरात्रैरुपयातामहीक्षितः बहूनि रत्नान्यादाय राज्ञो दशरथस्य ततो वसिष्ठः सुप्रीतो राजानमिदमब्रवीत् उपयातानरव्याघ्रराजानस्तव शासनात् मयापि सत्कृताः सर्वे यथार्हम् राजसत्तमा यज्ञयम् च कृतम् सर्वम् पुरुषैः सुसमाहितैः निर्यातु च भवान् यष्टुम् यज्ञायतनमन्तिकात् सर्वकामैरुपहृतैरुपेतम् वै समन्ततः द्रष्टुमर्हसि राजेन्द्र मनसेव विनिर्मितम् तथा वसिष्ठवचनादृश्य शृङ्गस्य चोभयोः दिवसे शुभनक्षत्रे निर्यातो जगतीपतिः ततो वसिष्ठप्रमुखाः सर्व एव द्विजोत्तमाः ऋष्यशृङ्गम् पुरस्कृत्य यज्ञकर्मारभंस्तदा यज्ञवाटम् गताः सर्वे यथा शास्त्रम् यथा विधि श्रीमांश्च सह पत्नीभिः राजा दीक्षामुपाविशत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 13 सर्गः।